विश्वरूपस्तोत्रं नाम श्रीललितास्तवराज देवा ऊचुः जयदेवी जगन्मातर् जय देवी परात्परे जय जयकल्याणनिलये जयकामाकलात्मिके जयकारी च जय जयकामाक्षी सुन्दरी जयाखिलसुराराध्ये मानदे जय ब्रह्ममये देवी ब्रह्मात् मकरसात्मिके जय नारायणी परे नन्दिताशेषविष्टपे जय श्रीकण्ठदयिते जय श्रीलितेऽम्बिके जय श्रीविजये देवि विजय श्रीसमृद्धिदे जातस्य जायमानस्य इष्टापूर्तस्य हेतवे नमस्तस्ते त्रिजगतां पालयित्रे परात्परे कलामुहूर्त तकाष्टा हर्मा शरदात्मने नमः सहस्रशीर्षायै सहस्रमुखलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणो रणुतरे देवी महतोऽपि परा परतरे मातस्तेजस्तेजीयसामपि अतलन्तु भवेत्पादौ वितलं जानुनीतवान् रसातलं देशः कुक्षिस्ते धरणी भवेत् हृदयं तु भुवर्लोकः स्वस्ते मुखमुदाहृतम् दृशश्चन्द्रार्कदहना दिशस्ते ओम्बिके। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयोखिला क्रीडा ते लोकरचना सखा ते चिन्मयः शिव आहारस्ते सदानन्दो वासस्ते हृदये सताम् दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुह घनास्ते तु तारकः कुसुमानि ते धर्माध्याबाहवस्ते सुरधर्माध्यायुधानिते यमाश्च नियमाश्चैव करपादारुहस्तथा स्तनौ स्वाहा स्वधाकारौ लोकोज्जीवनकारकौ प्राणायामस्तु ते नासा रसना ते सरस्वती प्रत्याहारस्त्विन्द्रियाणि ध्यानन्ते दिस्तु सत्तमा मनस्ते धारणा शक्तिहृदयं ते समादिकः महीरुहास्ते गरुहा प्रभातं वसनं तव भूतं भव्यं भविष्यश्च नित्यञ्च तव विग्रहः यज्ञरूपा जगद्धात्री विश्वग्रूपा च पावनी आदौ या दयाभूता ससर्जा निखिला प्रजा हृदयस्थापि लोकनामदृश्या मोहनात्मिका, नामरूपविभागं च या करोति स्वलीलया तान्यधिष्ठाय तिष्ठन्ति तेष्वसक्तार्थकामदा महादेव्यै सर्वशक्त्यै नमो नमः यदाज्ञया प्रवर्तन्ते ते वह्निसूर्यै दुमारुताः भूतानि तस्मै देव्यै नमो नमः या ससर्जाधिदातारं सर्गादावाधिभूरिदं दधरा स्वयमेवैका तस्मै देव्यै नमो नमः यथा धृता तु धरणि ययाकाशममे यया यस्या मुदेति सविता तस्मै देव्यै नमो नमः यत्रोदेति जगत्कृत्स्नं यत्र तिष्ठति निर्भरं यत्रान्तमेति काले तु तस्मै देव्यै नमो नमः नमो नमस्ते रजसे भवायै नमो नमः सात्विकसंस्थितायै नमो नमस्ते तमसे हरायै नमो नमो निर्गुणतः शिवायै नमो नमस्ते जगदेकमात्रे नमो नमस्ते जगदेकपित्रे नमो नमस्ते अखिलरूपतन्त्रे नमो नमस्ते नमस्तेऽखिलयन्त्ररूपे नमो नमो लोकगुरुप्रधाने नमो नमस्ते अखिलवाग्विभूत्यै नमोऽस्तु लक्ष्मी जगदेकतुष्ट्यै नमो नमः शाम्भवी सर्वशक्त्यै नादिमद्यान्तमपाञ्च भौतिकम् हव्याज्ञनोगम्यमतर्क्यवैभवम् अरूपमद्वन्द्वमदृष्टिगोचरम् प्रभावमग्र्यम् कतमम्बवर्णते प्रसीद विश्वेश्वरी विश्ववन्दिते प्रसीद विद्येश्वरी वेदरूपिणी प्रसीद मायमयि मन्त्रविग्रहे प्रसीदसर्वेश्वरी सर्वरूपिणी इति श्रीब्रह्माण्डमहापुराणे उत्तरभागे ललितोपाख्याने त्रयोदशोध्याये विश्वरूपस्तोत्रं नाम श्रीलितास्तवराजः